ज्ञानकाण्डम् अथ प्रथमोऽध्यायः। चरितानुसन्धानम्। नौम्युदेति यदज्ञानाज्जगद्रज्ज्वहिवत् पुनः यत्तत्त्वं मीलति ज्ञानां तं चिदानन्दसद्गुरुं भात्यनेकवदेकं सद्धिभेदादेकरूपया विदास्यैक्यं परं ब्रह्म तत्सत्यं दत्तसंज्ञितं बोद्धुं भूत्वा त्रिपुत्रस्वपदरसपरान् दिव्ययोगेन बालान् दत्ताख्यः कार्तवीर्यं यदुमपि च समान् स्वाश्रितानुद्दधार भूयोऽन्यान् श्रीपदाख्यः पुनरपि नृहरिः संज्ञया स्वीयभक्तान् कृष्णाभीमा तटस्थो जयति परगुरुस्मर्तृगाम्येष दत्तः योजोक्रियोस्पृहोऽप्येको बहुस्यामिति तृष्णया प्रकृत्या गुणमय्येदं ततानेशो जगत्प्रभुः आब्रह्मस्तम्भपर्यन्तं देहबुद्धीन्द्रियात्मकं सृष्टं चराचरं तत्र संवित् पात्रं नरोत्तमः इन्द्रियार्थे स्थितौ रागद्वेषौ येन जितौ सतु दैवी सम्पल्लभेन्मोक्षं तदर्थं सम्भवत्यजः गाढं प्रियोऽस्य भगवांस्तस्यायमपि तादृशः गुप्त्या अवतरत्यस्य लीलाधाम्नाप्यजोऽव्ययः युगे युगेऽवतीर्यापि कार्यान्ते व्यसृजत्तनूः एवं ब्राह्मेन् हि सम्प्राप्तो युगाष्टाविंशपर्ययः दारुणेऽस्मिन् कलौ प्राप्ते ज्ञात्वा स्वांशांशज्योतयः दयो न इत्याविरासीद्दत्तस्तु भगवान् स्वयं सकृष्णामरजातीरविहारी लोकपावनीः भिक्ष्वात्मनात्र सल्लीलाः कृत्वा दृश्योऽस्ति तत्र हि ओङ्कारोच्चारणं जातमात्रेण नयनं तथा स्वर्णतामयसोऽभ्यासमृतेऽपि ब्रह्मपाठनं तत्त्वोपदेशनं पित्रोर्बाल्ये तीर्थाटनं तथा योगाख्यापनसन्न्यासवर्त्मसंस्थापनेऽन्यथा कथं भाव्यं द्राघरणं प्रतीपाचरणैरुजः तथा वाचोऽपि विद्वत्ता दानं स्रागविप्रदुर्गतेः हरणं त्रिस्थलीयात्राचरणं मृतजीवनं वशागोदोहनं विश्वरूपाविष्करणं यतौ विद्वद्गर्वापहरणं निन्द्या स्याद्वेदवाचनं विश्वस्ताया अवैधव्यदानं कर्मप्रकाशनम् जरदेधः पल्लवतां नयनं निष्कलस्त्रियै सुप्रजस्त्वार्पणं कुष्ठहरणं दृष्टिमात्रतः क्षणेष्टग्रामगमनं छिन्नसस्यविवर्धनम् इत्यादिकं कृतं दिव्यं करोति च करिष्यति भपार्थिवरजों वंशगणकाः सन्तु कुत्रचित् भूयो गणेयोरुगुणगुणान् गुणयितुं ह्यलम् लीलाप्रादुष्कृतगुणरूपो रूपो गुणोऽप्यरम् श्रवश्रुत्या प्रविश्यान्तर्भक्तस्याघं धुनोत्यजः तदेकनिष्ठः पूतात्मा
जीवन्मुक्तो भवेत्ततः। निर्द्वन्द्वस्यारब्धभुजो देहः पततु वा न वा। तत्राज्ञानसमुत्पन्नद्वन्द्वाभावः प्रवर्तते। प्रारब्धान्ते स यात्येव कैवल्यं पदमुत्तमम्। अयं हि ब्रह्मभूयाप्तिसत्पथो नाक्षिगोचरः। मोहान्धानामसत्सङ्गविवेकानां कुसम्पदाम्। कृतस्ववर्णाश्रमदृष्टकर्मा विद्वांसदिष्टो गुरुदेवभक्तः। इहैव भुक्तिं च लभेत मुक्तिं सन्न्यास्यनेनैव पथा स योगी। एवं सुवृत्तं महिमानमीशितुः श्रुत्वास्य भीमामरजागमे ययौ। कश्चिद्भवभ्रष्टमनास्तुवन् गुरुं तप्तः शरण्यं श्रितकल्पशाखिनम्। गणेशं शारदां नत्वा श्रीगुरुं नामधारकः। द्विजस्तुष्टावघोरेऽत्र नृधाम्ना विश्रुतं हरिं। सर्वज्ञमां न जानीषे विश्वसाक्षिन्न चेक्षसे। विलापो न श्रुतो विष्णो मम श्रुत्वाप्युपेक्षसे। चेज्ज्ञातेऽत्र क्व वैक्लव्यं कथं दैन्यं त्वयेक्षिते। श्रुते चेच्छुः कुतोऽप्यर्हा त्वय्युपेक्षा दयानिधे। सर्वदेवेश्वरोऽपि त्वं नोऽपि कुलदैवतं। त्वां हित्वा कथमं याचे वेद्मीशं त्वापि वेत्सि माम्। सर्वोऽपि वेत्ति भूपं न भूपः सर्वं तथोचितम्। अज्ञे तु त्वयि सर्वज्ञे कथं श्लाघ्यमिदं विभो। नासेवकाया दात्रेऽपि चेद्दास्यस्युचितं न तत्। सेवेच्छुश्रीश किं दाता तद्वत् प्रत्युपकार्यपि। ज्योतिर्द्योतमिहाब्दोऽम्बुसेवो नेर्पयति ध्रुवे। पदं बिभीषणे दात्रोर्दत्तं मे देह्यतः प्रियम्। निधयस्तेऽनुगादास्यः सिद्धयः श्रीस्तु किङ्करी। तत्ते किं भगवन् देयं किं कार्यं परिपूर्णते। स्वसेवककुलं भूमौ पालयन्ति नृपा अपि। कुतो मोपेक्षसे दीनं मत्पूर्वार्चितविश्वभृत्। देवेश मे पराधैश्चेदायास्यन्तर्विषादताम्। पत्ताडितार्भकैः किं नु प्रसूरुष्यति मानुषी। जीवनं पितरौ यत्र भिन्ना वन्यतराच्छिशोः। त्वं तु भयं मे किं कार्यं निर्घृणे विश्वभृत् त्वयि। साहसं कुरु मेत्युक्त्वा यथा दारुभिनत्तिभिः। तथा साहजिकैर्दोषैर्निन्दां यंहः करोम्यहम्। आघे पुण्यवतः प्रोक्तं प्रायश्चित्तमवेक्ष्य माम्। आरात् पलायते भीत्या शार्दूलमिव शृङ्गिणी। मालिन्यदोषभीत्या तु माशराशेः पृथक् किमु। कार्यं जपो मदङ्गाघात् किं करोति पृथग्घरे। मादृक्पापहरे नास्ति भवादृङ्नास्ति पापः। पाह्यनन्याश्रयं दीनं त्यक्त्वौदासीन्यमीश माम्। द्रवन्त्यपि शिलाः श्रुत्वा मद्विलापं दयानिधे।
कारुण्यं ते कुतो यातं म्रियमाणं न वेत्सि यत् एवं विलाप्य मार्गेऽसौ गुरुध्यानैकतानहृत् तस्थौ प्रायोपवेशेन दैवात् स्वप्नस्तदाभवत् धेनुर्वत्सं यथोपैति भगवान् भक्तवत्सलः प्राप्यावधूतवेषेण स्वप्ने मुं पर्यतोषयत्। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे चरितानुसन्धानं नाम प्रथमः। अवधूतचिन्तन श्री गुरुदेव।